श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चविंशत्युत्तरशततमः सर्गः। विभीषणेन सकलवानरसम्माननम्। उपस्थितं तु तं दृष्ट्वा पुष्पकं पुष्पभूषितम् अविदूरस्थितो रामं प्रत्युवाच विभीषणः। स तु बद्धाञ्जलिः प्रह्वः विनीतो राक्षसेश्वरः अब्रवीत् त्वरयोपेतः किं करोमीति राघवम्। तमब्रवीन्महातेजाः लक्ष्मणस्योपसृण्वतः विमृश्य राघवो वाक्यम् इदं स्नेहपुरस्कृतम्। कृतप्रयत्नकर्माणः विभीषणवनौकसः रत्नैरर्थैश्च विविधैः भूषणैश्चापि पूजया। सहैभिः अजिता लङ्का निर्जिता राक्षसेश्वरा हृष्टैः प्राणभयं त्यक्त्वा सङ्ग्रामेष्वनिवर्तिभिः। तयिमे कृतकर्माणः पूज्यन्तां सर्ववानराः धनरत्नप्रदानेन कर्मैषां सफलं कुरु। एवं सम्मानिताश्चेमे मानार्हा मानदत्वया भविष्यन्ति कृतघ्नेन निर्वृता हरियूथपाः। त्यागिनं सङ्ग्रहीतारं सानुक्रोशं यशस्विनं सर्वे त्वाम् अवगच्छन्ति ततः सम्बोधयाम्यहम्। हीनं रतिगुणैः सर्वैः अभिहन्तारमाहवे त्यजन्ति नृपतिं सैन्याः संविघ्नास्तं नरेश्वरम्। एवं उक्तस्तु रामेण वानरांस्तान् विभीषणः रत्नार्थैः संविभागेन सर्वानेवाभ्यपूजयत्। ततस्तान् पूजितान् दृष्ट्वा रत्नैरर्थैश्च यूथपान् आरुरोह ततो रामः तद्विमानम् अनुत्तमम्। अङ्केनादाय वैदेहीं लज्जमानां यशस्विनीं लक्ष्मणेन सह भ्रात्रा विक्रान्तेन धनुष्मता। अब्रवीच्च विमानस्थः पूजयन् सर्ववानरान् सुग्रीवं च महावीर्यं काकुत्स्थः स विभीषणम्। मित्रकार्यं कृतमिदं भवद्भिर्वानरोत्तमाः अनुज्ञाता मया सर्वे यथेष्टं प्रतिगच्छता। यत्तु कार्यं वयस्येन सुहृदा वा परन्तप कृतं सुग्रीव तत्सर्वं भवता धर्मभीरुणा। किष्किन्धां प्रतियाह्याशु स्वसैन्येनाभिसंवृतः स्वराज्ये वसलङ्कायां मया दत्ते विभीषणा। न त्वां धर्षयितुं शक्ताः सेन्द्रा अपि दिवौकसः
अयोध्यां प्रति यास्यामि राजधानीं पितुर्मम अभ्यनुज्ञातुमिच्छामि सर्वांश्चामन्त्रयामि वः। एवमुक्तास्तु रामेण वानरास्ते महाबलाः ऊचुः प्राञ्जलयो रामं राक्षसश्च विभीषणः। अयोध्यां गन्तुमिच्छामः सर्वान्नयतु नो भवान् उद्युक्ता विचरिष्यामः वनानि नगराणि च। दृष्ट्वा त्वाम् अभिषेकार्द्रं कौसल्याम् अभिवाद्य च अचिरेणागमिष्यामः स्वान् गृहान् नृपतेः सुता। एवम् उक्तस्तु धर्मात्मा वानरैः स विभीषणैः अब्रवीद्राघवः श्रीमान् स सुग्रीवविभीषणान्। प्रियात् प्रियतरं लब्धं यदहं स सुहृज्जनः सर्वैर्भवद्भिः सहितः प्रीतिं लप्स्ये पुरीं गतः। क्षिप्रम् आरोह सुग्रीव विमानं वानरैः सह त्वमध्यारोह सामात्यः राक्षसेन्द्र विभीषण। ततस्तत्पुष्पकं दिव्यं सुग्रीवः सहसेनया अध्यारोहत् त्वरन् शीघ्रं सामात्यश्च विभीषणः। तेष्वारूढेषु सर्वेषु कौबेरं परमासनं राघवेणाभ्यनुज्ञातम् उत्पपात विहायसम्। ययौ तेन विमानेन हंसयुक्तेन भास्वता प्रहृष्टश्च प्रतीतश्च बभौ रामः कुबेरवत्। ते सर्वे वानरा हृष्टाः राक्षसाश्च महाबलाः यथा सुखम् असम्बाधम् दिव्ये तस्मिन्नुपाविशन्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 25-शततमः सर्गः।